नमः संस्कृताय मित्राणि स्वागतमस्ति भवतां भवतीनां च सरल संस्कृत संभाषण यूट्यूब दृश्ये वयं प्रथमा दीक्षायाः पुस्तकस्य अध्ययनं कुर्मः। गृहिण्योः संभाषणं वयं पश्यामः, शृण्मः, ध्यानेन वयम् अपि संभाषणं कुर्मः। तृतीया विभक्तेः अभ्यासः भविष्यति, वयम् अभ्यासं कुर्मः। गृहिण्योः संभाषणम् इदानीं वयं पश्यामः, शृण्मः, तृतीया विभक्ते अभ्यासं कुर्मः। इदानीं मालती शारदा इति द्वे गृहिण्यो वर्तेते। तर्हि वदतु भार्गवी, भवती, मालती, शारदा शील वदतु, द्वयोः परस्परं संभाषणं वयं शृणुमः। मालती, शारदे, किं करोति भवती? नाम न वक्तव्यं, केवलं स्ववाक्यं। यथा शारदे किं करोति भवती? शारदे, किं करोति भवती? अहो मालती, आगच्छतु, उपविशतु, कुशलिनी किम्? आम्, सर्वं कुशलं। भवती स्वकार्यं करोतु, अहं तत्रैव अन्तः आगच्छामि। मम पाकः न समाप्तः। अद्य भोजनार्थं बान्धवाः आगच्छन्ति, अतः विशेषपाकः। तर्हि किं किं करोति? आलुकेन क्वथितं करोमि, कूष्माण्डेन तेमनं करोमि। बहु मरीचिकाः सन्ति खलु? मरीचिकया किं करोति? लघुमरीचिका कटुः, महामरीचिकया भर्जं करोमि। कहि व्यञ्जनं करोति? भिण्डिनकैः व्यञ्जनं करोमि। उर्वारुकेन किं करोमि इति चिन्तयामि। उर्वारुकं गृञ्जनकं च योजयित्वा कोसंबरीं करोतु भो, बहु स्वादिष्टं भवति। तथैव करोमि। पायसमपि करोमि, पर्पटान् अपि भर्जयामि। मम पतिः बहु इच्छति। अहमपि किञ्चित् साहाय्यं करोमि। मास्तु भो, भवती उपविशतु, मया सह सम्भाषणं करोतु, अहं सर्वं करोमि। तर्हि अहं सर्वेषां रुचिं पश्यामि, सर्वं भवती करोतु। बहु शोभनम्, उत्तमं संभाषणं भवत्योः गृहिण्योः। अत्र तृतीया विभक्तेः प्रयोगः अस्ति अस्मिन् संभाषणे। कुत्र कुत्र अस्ति तृतीया विभक्तेः प्रयोगं? कृपया दर्शयतु, वदतु। यथा भोजनार्थं वदतु वदतु। अस्ति न वा? तृतीया विभक्ति शारदा वदति। आलुकेन, कूष्माण्डेन, आम्, आलुकेन। मरीचिकया। आलुकेन अत्र तृतीया विभक्ति। आलुकेन किं करोमि? आलुकेन क्वथितं करोमि, कूष्माण्डेन तेमनं करोमि। तेमनं करोमि। तत्रापि तृतीया विभक्ति कूष्माण्डेन, आलुकेन। अग्रे मरीचिकया। मरीचिकया। मरीचिकया, महामरीचिकया भर्जं करोमि। इतोपि विण्डिनकैः कुत्र वर्तते? वाक्यं वदतु। भिण्डिनकैः व्यञ्जनं करोमि। व्यंजनम करोमि। भिंडी की सब्जी है ना, विण्डिनकैः व्यंजनम करोमि। उर्वारुकेण उर्वारुकेन किं करोमि इति चिन्तयामि। इतोपि अग्रे वर्तते
कुत्रापि वर्तते तृतीया विभक्तेः प्रयोगः अग्रे नास्ति। नास्ति। एवं प्रकारेण अस्मिन् पाठे तृतीया विभक्तेः प्रयोगः दृश्यते। अग्रिमः पाठः पुनः गृहिण्योः सम्भाषणम् एव वर्तते। तर्हि वदतु इदानीं शीला गीता। अत्र आसीत् आसन् आसम् आस्म इति प्रयोगः वर्तते। वदतु। हरिः ओम गीते अस्ति किं गृहे? ओह शीले, किं भोः दर्शनमेव दुर्लभम्। कुत्र गतवती आसीत्? कुत्रापि न गताहं, गृहे एव आसम्। 15 दिनेभ्यः बहूनि कार्याणि। भवती अपि न आगतवती खलु? अहं मम भगिनी परिवारः मम पुत्री च तिरुपतिं गतवन्तः आस्म। तत्र अस्माकं गृहस्य पूजा आसीत्। तत्र तु जनानां सम्मर्दः एव आसीत्। तत्सर्वं समाप्य ह्यः एव आगताः। मम गृहे पुरातनानि कानिचित् भग्नानि नष्टानि च वस्तूनि आसन्। तानि विक्रीय अन्यानि नूतनानि वस्तूनि आनीतवन्तः स्मः। तदेव कार्यम्। तद्दिने आपणगमनसमये मार्गे भवत्याः पुत्रः मिलितवान् आसीत्। सः उक्तवान् यत् मम जनन्याः गृहे बहूनि कार्याणि इति। स्वीकरोतु प्रसादम्। सुशीला अपि नास्ति नगरे इति मन्ये। सा तु नगरे एव अस्ति। ह्यः मम गृहम् आगता आसीत्। एवम् आगच्छतु सा, सम्यक् तर्जयिष्यामि ताम्। अहम् आगच्छामि। अद्य मम गृहं प्रति मम माता आगच्छति। सा 6 दिनानि अत्रैव वासं करिष्यति। अतः सप्ताहं यावत् नागच्छामि। बहु शोभनम्। तर्हि अस्मिन् पाठे पाठ्यबिन्दुः कः आसीत् पुनः आसन् आसम् आस्म। सः आसीत् ते आसन् सा आसीत् ताः आसन्। एक वचने सः आसीत् सा आसीत् शोभनं वा? पुल्लिंगे सः आसीत् सः गृहे आसीत् वह घर में था स गृहे आसीत् वह घर में थी सा गृहे आसीत्। बहुवचने वे सब घर में थे ते गृहे आसन्। पुल्लिंग स्त्रीलिंगे ताः गृहे आसन्। मैं घर में था अहम गृहे आसम्। पुल्लिंगेऽपि अहम स्त्रीलिंगेऽपि अहम। बहुवचने वयं गृहे आस्म इति वयं वदामः। अत्र पाठे कुत्र कुत्र वर्तते आसीत् एकं वाक्यं वदतु। कुत्र अस्ति आसीत् आसन् इति एतेषां पदानां क्रियापदानां प्रयोगं कुत्र वर्तते वदतु ध्यानेन। कुत्र गतवती आसीत्? शीला पृच्छति गीतां। हरिः ओम गीते अस्ति किं गृहे? गीता वदति ओ शीले किं भो दर्शनमेव दुर्लभम्। कुत्र गतवती आसीत्? शीला वदति कुत्रापि न गताहं गृहे एव आसम्। 15 दिनेभ्यः बहूनि कार्याणि। भवती अपि न आगतवती खलु? गीता वदति अहं मम भगिनी परिवारः मम पुत्री च तिरुपतिं गतवन्तः आस्म। अब यहाँ बहुवचन हो गया।
अहम आसम वयम आस्म। तो अहम अस्ति तथा मम भगिनी परिवारः मम पुत्री, बहुत हो गए ना, तो इसीलिए तिरुपति गतवन्तः आस्म, वयम आस्म, अहम आसम। अग्रे वदति गीता, तत्र, तत्र अर्थात तिरुपतौ, तिरुपति में, तत्र अस्माकं गृहस्य पूजा आसीत्। तिरुपतो अस्माकं गृहस्य का आसीत्? पूजा, एकवचने अस्ति खलु पूजा, अतः आसीत्। तत्र तु जनानां सम्मर्दः, सम्मर्दः अर्थात भीड़, सम्मर्दः अर्थात भीड़, वहां लोगों का बहुत ज्यादा भीड़, लोग सम्मर्दः एव आसीत्, भीड़ ही था। तत्सर्वं समाप्य ह्य एव आगता। शिला वदति, मम गृहे पुरातनानि कानिचित् भग्नानि नष्टानि च वस्तूनि आसन्, बहुवचने प्रयोग, मेरे घर में, मम गृहे पुरातनानि कानिचित्, कुछ पुराने, भग्नानि है ना, नष्टानि फटे, नष्ट, वस्तूनि आसन्, बहुवचन, वस्तु वस्तूनि वस्तूनि, वस्तु वस्तूनि वस्तूनि आसन्, वस्तु आसीत्, वस्तूनि आस्ताम्, वस्तूनि आसन्। तानि अर्थात वस्तूनि, वे सारे, तानि वस्तूनि विक्रीय, बेच करके, अन्यानि नूतनानि वस्तूनि आनीतवन्तः, उन सबको बेच करके किम आनीतवन्तः, अन्यानि, अन्यानि नूतनानि वस्तूनि आनीतवन्तः। अग्रे स्मः तदेव कार्यम्। गीता वदति, तद्दिने आपण गमन समय, उस दिन, तद्दिने, तद्दिने अर्थात उस दिन, आपण बाजार, आपण इत्युक्ते मार्केट, गमन समय मार्गे भवत्याः पुत्रः, रास्ते में कौन मिला, आपका पुत्र, भवत्याः पुत्रः मिलितवान आसीत्, मिला था, एक है ना पुत्र, मिलितवान आसीत्, कस्याः पुत्रः मिलितवान आसीत् मार्गे आपण गमन समय तद्दिने, उत्तरं ददातु, वदतु। शीलायाः पुत्रः खलु, गीता वदति, तर्हि कस्याः पुत्रः भविष्यति? शीलायाः। शीलायाः पुत्रः। यदा मार्गे मिलितवान आसीत्, सः उक्तवान्, अर्थात पुत्रः उक्तवान्, यत् मम जनन्याः अर्थात मातुः, मम मातुः गृहे बहूनि कार्याणि, कार्यं कार्ये कार्याणि इति। शीला वदति, स्वीकरोतु प्रसादम्, सुशीलापि नास्ति नगरे इति मन्ये। गीता वदति, सा तु नगरे एव अस्ति, अस्ति है, वह तो नगर में ही है, यह मम गृहम् आगता आसीत्। अब देखो यहाँ, यह बीता हुआ कल, यह मम गृहम् आगता आसीत्, आई थी, आसीत्। शीला वदति, एवं आगच्छतु, सा सम्यक तर्जयिष्यामि, आए उसको अच्छे से डांट फटकार लगाऊंगा। गीता वदति, आम् अहम आगच्छामि, अद्य मम गृहं प्रति मम माता आगच्छति, सा 6 दिनानि अत्रैव वासं करिष्यति अत्र, अतः सप्ताहं यावत् नागच्छामि। शीला वदति, तिष्ठतु भो, सर्वदा भवत्याः त्वरा, तुमको तो बड़ा जल्दी लगा हुआ रहता है, तिष्ठतु भो,
सर्वदा भवत्याः त्वरा किंचित् तिष्ठतु गीता वदति नैव भवती अन्यथा मा चिन्तयतु आगच्छामि पुनः शीला वदति अस्तु तर्हि पुनर्मिलावः अस्मिन् पाठे कुत्रचित् प्रश्नः अस्ति शङ्का अस्ति चेत् पृच्छतु कुत्रचित् यदि कश्चित् प्रश्नः वर्तते निश्चयेन पृच्छतु कोई प्रश्न है समझ में आ रहा है अर्थ अवगम्यते भार्गवी जी सर। समझ में आ रहा है ना ठीक इतः परम पुनः पाठ वर्तते माता पुत्रयोः संभाषणम् इसके बाद कौन सा है माता पुत्रयोः संभाषणम् अत्र द्वितीया विभक्ति लोट लकार मध्यम पुरुष एक वचनस्य प्रयोगः वर्तते अग्रिमे कालांशे पठामः शोभनमस्ति शोभनमोद साथियों इस प्रकार से यह पाठ यहीं पे समाप्त होता है आगे हम फिर पढ़ेंगे माता पुत्रयोः संभाषणं वयम् अग्रे पुनः पठिष्यामः ज्ञास्यामः नमो नमः जयतु संस्कृतं जयतु भारतम्